अभिवादे आकाशवाण्याः अस्मिन् विशिष्टे संस्कृत साप्ताहिकी कार्यक्रमे भवतां सर्वेषां स्वागतं करोमि। अहं नरेन्द्र दत्तस्य मवालः। अत्र संस्कृत जगतः नूतनाः नानाविधाः विचाराः प्रस्तूयन्ते। प्रियाः श्रोतारः, कोविड महामारीं विरुध्य समग्रमपि विश्वं संघर्षरतं वर्तते इति तु जानन्ति एव भवन्तः। तर्हि आयान्तु सर्वादौ वयं सुरक्षा संकल्पं स्वीकुर्मः। मुखावरकं संधारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। श्रोतारः, नैतिक मूल्यानां अतीव महत्वं वर्तते अस्माकं जीवने। नीतिशास्त्रेषु नैतिक मूल्यानां इदं वैशिष्ट्यं बहुचर्चितम् अस्ति। तर्हि आयान्तु शृणुमः अस्य कार्यक्रमस्य शुभारम्भाय सद्विचार शिष्टाचार पूरितं चरणप्रियं सुभाषितमेकम्। सुभाषितं प्रस्तौति अस्मदीया सहयोगिनी लता। अधीतेदं यथा शास्त्रं नरो जानाति सत्तमः धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभम्। जो व्यक्ति शास्त्रों के सूत्रों का अभ्यास करके ज्ञान ग्रहण करेगा, उसे अत्यंत वैभवशाली कर्तव्य के सिद्धांत का ज्ञान होगा, उसे अच्छाई और बुराई का भी ज्ञान होगा और अंततः उसे सर्वोत्तम का भी ज्ञान होगा। उत्तमा उक्ति। सर्वस्य लोचनम शास्त्रम यस्य नास्त्यंध एव सः। मित्राणि, अधुना अग्रेसरामः कार्यक्रमानुकूलं प्रसंग प्रभागं प्रति। श्रुति स्मृति पुराणादिषु स्तुति परम्परा अनादिकालादेव प्रचलिता वर्तते। तामेव परम्पराम् अनुसृत्य शिवस्तवनं प्रस्तौति दिव्यानन्द झा। श्रूयन्ताम् तावत्। नागाधिराज सुविराज कलेवराय नित्यं श्मशान रमणाय भयंकराय उद्दंड शत्रु समवाय विभंजकाय नित्यं नमः स्मरहराय शिवान्विताय भस्मासुर प्रखर गर्व विखंडनाय भूत प्रमीत सुहृदेद्भुत भूतिदाय भस्मानुलेपन विभूषित विग्रहाय नित्यं नमः स्मरहराय शिवान्विताय। सुमधुरेयं प्रस्तुतिः। श्रोतृवृन्दाः, इदानीं श्रूयन्ताम् साप्ताहिक वार्ता भागम्। जगति विविध कार्याणि अहर्निशं प्रवर्तन्ते, एतादृशीः विविधाः जागतिक वार्ताः प्रसारयति मम सहयोगिनी सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्र मोदिना ग्लासो नगर्याम् ऋतु परिवर्तन शिखरोपवेशने संवेदनशील युतेभ्यः देशेभ्यः अवसंरचना इत्यस्य पदक्षेपस्य शुभारम्भो विहितः। कॉप 26 ऋतु परिवर्तन शिखर सम्मेलने सन्धिपत्रेषु आगामिषु 30-2000 वर्षं यावत् वृक्षाणां छेदनं रोद्धुं सहमतिः प्रकटिता। अफगानिस्तानस्य राजधान्यां काबुल नगर्याम् सैन्य चिकित्सालये संजाते बम विस्फोटे 19 जनाः मृताः, 50 च आहताः संसूच्यन्ते। मित्राणि, अग्रिमे ज्ञान विज्ञानाख्ये साक्षात्कार क्रमे स्वस्तिवाचकः सुनील जोशी महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानस्य सचिवेन प्रोफेसर विरूपाक्ष जड्डीपालेन सह संवादं साधयति। आगच्छन्तु जानीमः भारतीय ज्ञान प्रवाहं प्रति श्रीमतां विरूपाक्ष महोदयानां विचारान्। महर्षि बादरायण व्यास सम्मानेन सम्मानितः बहुभाषा कोविदः उज्जैनस्थ महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानस्य च सचिवः प्रोफेसर विरूपाक्षः जड्डीपाल वर्यः अद्य विराजते अस्माभिः सह आकाशवाण्याः कार्यक्रमे संस्कृत साप्ताहिकी इत्यत्र।
आचार्य अत्र भवताम हार्दम स्वागतम कार्यक्रमे अस्मिन् अस्मदीय संस्कृत साप्ताहिकी निर्मात्री वृंद पक्षतः आकाशवाणी श्रोतृ पक्षतश्च अद्य भवताम पुरस्तात् अहम् उपस्थितः अस्मि। भवताम समेषां नमो वाकाः समर्प्यन्ते। आचार्य महर्षिणा सान्दीपिन्या कथम् एकं महत् शिक्षण केन्द्रस्य स्थापना कृता पुरा काले, का च अस्ति तेषां शिष्य सम्पदा इति विषये अस्मिन् वयं स्मः ज्ञातुकामाः। सर्वप्रथमम् महाभारत काले उज्जयिन्यां महर्षेः सान्दीपनेः प्रसिद्धं विद्याकेन्द्रमासीत्। तच्च विद्याकेन्द्रं पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च चतुर्दश इति निर्दिष्टानां चतुर्दश विद्यानां अथ च चतुष्षष्टिकलानां च प्रसिद्धं विद्याकेन्द्रमासीत्। तस्मिन् केन्द्रे सहस्रशः विद्यार्थिनः भारतस्य नानादिग्भ्यः समागत्य विद्याध्ययनं कुर्वन्ति स्म, कलानाम् अध्ययनं कुर्वन्ति स्म। तत्र एतादृशं प्रसिद्धं विद्याकेन्द्रम् इति सर्वत्र प्रथितमासीत्। भगवान् श्रीकृष्णः, तद्भ्राता बलरामः, तयोः मित्रं सुदामा च अस्मिन् गुरुकुले अध्ययनम् अकार्षुः। तस्य उल्लेखः भागवतपुराणस्य दशमे स्कन्धे इत्थम् उपलभ्यते। अथो गुरुकुले वासम् इच्छन्तौ उपजग्मतुः, काश्यं सान्दीपनिं नाम ह्यवन्ति पुरवासिनम्। आचार्य वर्तमाने समये महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानम् इति नामकं यत् संस्थानम् अस्ति प्रसिद्धम्, अस्य प्रतिष्ठानस्य कानि सन्ति मुख्योद्देश्यानि? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः अस्ति। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य पुनः प्रचारः भवेत्। सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः तदा एव साध्यः भवति यदि प्रतिग्रामम् अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रिय आदर्श वेदविद्यालयस्वरूपः प्रसिद्धः वेदविद्यालयः स्थाप्यते, यस्मिन् वेदविद्यालये वेदविद्यया सह आधुनिकाः अपि विद्याविशेषाः अस्माभिः पाठ्यन्ते। तत्र परिष्कृतमनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेदविद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आचार्य यथा इतिहासकाराः सामाजिकाः कथयन्ति यत् वैदिकी संस्कृतिः अस्ति विश्वस्य पुरातनी अद्वितीया च संस्कृतिः, परञ्च अधुना वैदिक गुरुकुलानां विद्यार्जन केन्द्राणां संख्या न्यूनतरा भवति अस्माभिः दृश्यते च। अहं भवता ज्ञातुम् इच्छामि यत् केन प्रकारेण जनसमुदायं पुनः अस्याः वैदिकी शिक्षायाः महत्वेन सह योजयितुं शक्यते प्रतिदिनम्। अस्मिन् विषये किम् अस्ति भवतां मन्तव्यम्? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः अस्ति। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य पुनः प्रचारः भवेत्। सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः तदा एव साध्यः भवति यदि प्रतिग्रामम् अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रिय आदर्श वेदविद्यालयस्वरूपः प्रसिद्धः वेदविद्यालयः स्थाप्यते, यस्मिन् वेदविद्यालये वेद
विद्यया सह आधुनिकाः अपि विद्याविशेषाः अस्माभिः पाठ्यन्ते। तत्र परिष्कृत मनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेदविद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आकाशवाण्याः संस्कृत साप्ताहिकी नामके कार्यक्रमे एषः अवसरः कल्पितः इति अहं महर्षि सान्दीपनि राष्ट्रिय वेदविद्या प्रतिष्ठानस्य पक्षतः आकाशवाण्याः अधिकारिणः प्रति मम धन्यवादान् आविष्करोमि। प्रणामाः नमस्काराश्च। आचार्यो, वैदिक्याः संस्कृत्याः यन्निदर्शनं भवता प्रतिपादितं तेन वयं सर्वे जाताः लाभान्विताः। किञ्च अमुं महत्त्वं विज्ञाय विश्वम् आलोकयितुम् अस्माकं युवानः जिज्ञासवश्च भवतां प्रतिष्ठानेन सह अवश्यं भविष्यन्ति संयुक्ताः इति अहं मन्ये। अस्य संवादस्य कृते भवते अतिशयो धन्यवादः। नमो नमस्ते। संस्कृत समाराधकाणां कृते नूनं महत्प्रेरणादायकाः भविष्यन्ति भारतीय संस्कृतेः संस्कृतस्य च प्रचाराय प्रतिबद्धस्य प्रोफेसर विरूपाक्षवर्यस्य विचाराः। मित्राणि, अधिविश्वं संस्कृत संवर्धनाय विविधाः गतिविधयः नित्यनूतन नवाचाराः च प्रवर्तन्ते। अग्रिमे संस्कृत दिग्दर्शनक्रमे भवतां समक्षे तानेव अभिनवाचारान् प्रस्तौति अस्मदीयः सहयोगी युवराज भट्टरायी। संस्कृतं मम जीवनम् इत्याख्येन समवायेन आगामी दिसम्बर मासावसाने प्रसव पूर्व शिक्षा इति विषये सुप्रजा इत्याख्या त्रिदिवसीया कार्यशाला आयोजयिष्यते। अस्याः कार्यशालायाः उद्देश्यमस्ति यत् बालकस्य शिक्षा जन्मतः पूर्वमेव प्रारब्धा भवेत् इति। साकमेव अस्याः कार्यशालायाः उद्देश्यं सचेत गर्भावस्थायाः नैकेषाम् आयामानां गवेषणापि वर्तते। अस्यां कार्यशालायां नवविवाहिताः, आपन्नसत्त्वाः, अभिभावकीय शिक्षकाः, मनोवैज्ञानिकाः, शिक्षाविदः, चिकित्सकाः, प्रसूति विशेषज्ञाः, स्त्रीरोग विशेषज्ञाश्च भागं वोढुं शक्ष्यन्ति। अथ चास्मिन् ज्ञानानुष्ठाने मुख्य वक्तृरूपेण डॉक्टर माला कपाडिया, डॉक्टर संपदानंद मिश्र, डॉक्टर कल्याणी च निज विचारान् प्रस्तोष्यन्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रणवीर परिसरस्य संस्कृतं भारतम् इति आमुख पटल समूहस्य च संयुक्त तत्वावधाने पञ्चदिवसीय कालिदास समारोह ऐषमः नवम्बर मासस्य दशम दिनांकतः चतुर्दश दिनांक पर्यन्तम् आयोजयिष्यते, यत्र प्रतिदिनं सायं सप्तवादनतः कालिदासस्य काव्यानां सस्वरं वाचनं छात्राः, अध्यापकाः, विद्वज्जनाश्च करिष्यन्ति। अस्मिन् कार्यक्रमे भागग्रहणेच्छुकैः जनैः काव्यपाठाय गूगल फार्म इत्यत्र नूनमेव पञ्जीकरणं कर्तव्यं भविष्यति। संस्कृत ज्ञान गोदावरीयं सततं प्रवहतु इति कामये। श्रोतारः, अनादिकालादेव भारतीय संस्कृति समाश्रिता अस्ति कथा कथन परम्परा। आबालवृद्धेभ्यः कथा श्रवणं सर्वेभ्यः एव रोचते। अद्यतनं कथा वैशिष्ट्यं ज्ञातुमुत्सुकाः भवन्तः शृण्वन्तु अग्रिमे बालं मनोवल्लरी प्रभागे एकां बालकथाम्। बालकथां श्रावयति साधना शर्मा। बालः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सिंहः मशकाश्च। एकस्मिन् वने एकः सिंहः सुप्त्वा प्रबुद्धः अभवत्। तदानीम् एव मशकानां समूहः ततः गच्छन् आसीत्। मशकं दृष्ट्वा सिंहः अवदत्, अहं वनस्य राजा अस्मि, अहं बलिष्ठः,
कुतोपि विभीतः न भवामि। एते मशकाः गच्छन्ति, कोऽपि तान् मशकान् चूर्णीकर्तुं शक्नोति। मशकाः श्रुत्वा क्रुद्धाः अभूवन्। ते उक्तवन्तः, रे दुष्टा सिंहा, व्यर्थं गर्वं मा कुरु। सिंहः अवदत्, वाचाल मशक, अहम् इदानीमेव तव वधं करोमि। एतत् श्रुत्वा सर्वेपि मशकाः क्रुद्धः अभूवन्। सिंहस्य उपरि आक्रमणं कृतवन्तः। सर्वेपि मिलित्वा द्रष्टुम् आरब्धवन्तः। सिंहः करप्रहारेण कांश्चन मशकान् हतवान्, किन्तु मशकानां संख्या बृहती आसीत्। सिंहः तदनन्तरं भीतः ततः पलायितवान्। मशकाः सिंहम् अन्वगच्छन्, दशनं कृतवन्तः। अन्ते सिंहः प्रार्थयति, मशकाः मां मुञ्चत, अहं व्यर्थं गर्वं न करिष्यामि। तदा मशकाः सिंहम् अमुञ्चन्। अतः बालाः, शिक्षा अस्ति, एकतायाम् एव बलम् अस्ति। सम्मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यदन्तर्गतम् अधुना मम सहयोगिनी मुदिता वेतालः भाषावैविध्य परिचायकं संस्कृत हिन्दी कन्नड भाषा संयोगं प्रस्तौति। संस्कृत भाषया सह कन्नड भाषायाः संयोगमिदं नूनं स्यात् कर्णप्रियम्। प्रथमं वाक्यमस्ति, सद्यैव किं पर्व आमानितम्। पहला वाक्य है, अभी कौन सा पर्व मनाया गया है। कन्नड में इगयावा हब्बवन्नु आचर सलागुतदे। द्वितीयं वाक्यमस्ति, सद्यैव दीपावली पर्व आमानितम्। दूसरा वाक्य है, अभी दीपावली पर्व मनाया गया है। कन्नड में ईगस्ते दीपावली हब्बवन्नु आचरिस लागिदे। तृतीयं वाक्यमस्ति, दीपावल्यां जनाः किं कुर्वन्ति। तीसरा वाक्य है, दीपावली पर लोग क्या करते हैं। कन्नड में दीपावली दिवस जनरु एन मार्तारि। चतुर्थं वाक्यमस्ति, दीपावल्यां जनाः महालक्ष्म्याः पूजनं कुर्वन्ति। चौथा वाक्य है, दीपावली पर लोग महालक्ष्मी की पूजा करते हैं। कन्नड में दीपावली दिन जनरु महालक्ष्मी पूजे मार्तारे। पंचमं वाक्यमस्ति, अस्मिन् दिने जनाः परस्परं सुखपूर्वकं मिलन्ति। पांचवा वाक्य है, इस दिन लोग एक दूसरे से सुखपूर्वक मिलते हैं। कन्नड में आ दिन जनरु परस्पर भेटी आगतरे। धन्यवादाः। मित्राणि, इदानीं श्रूयन्ताम् अस्मिन् सप्ताहे घटितानाम् इतिहासगतानाम् घटनानाम् उल्लेखः अग्रिमे आन्वीक्षिकी प्रभागे। नवम्बर मासस्य द्वितीय दिनांके सिक्खमतानुयायिनां चतुर्थगुरोः गुरुरामदासस्य जन्म अभवत्। नवम्बर मासस्य तृतीय दिनांके स्वतंत्र भारतस्य तत्कालीन प्रधानमन्त्री जवाहरलाल नेहरू संयुक्तराष्ट्र महासभायां प्रथम भाषणं दत्तवान्। नवम्बर मासस्य चतुर्थे दिनांके केन्द्र सर्वकारेण गंगा नदी राष्ट्रनदी घोषिता। प्रियाः शुभचिन्तकाः, सम्प्रति समापन्नास्ति प्रत्यावर्तन वेला, साम्प्रतम् अनुज्ञापयन्तु। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवताम् स्नेहानुराग संवलिता प्रतिक्रिया प्रेषण परम्परेयम् अस्माभिः सततम् ईष्यते। तदर्थम् ईमेल संकेतोऽस्ति sanskritsaptahiki@gmail.com। अधुना विरमामः, अग्रिमे सप्ताहे नवमेकमङ्कमादाय पुनरागमिष्यामः। नमो नमः।